नमो नमः। एकादश कक्षायाः ऋतिका प्रथमः भागः संस्कृतपुस्तकस्य पञ्चमपाठस्य अनुशिक्षणे भवतां स्वागतम्। मित्राणि, अद्य वयं पञ्चमपाठस्य प्रथमभागं पठामः। पाठस्य नाम अस्ति मानसं मम विकसितं कुरु। अस्मिन् शीर्षके 4 पदानि सन्ति। तेषां शब्दार्थान् भावं च अवगच्छामः। मानसम् इति मानस अकारान्त नपुंसकलिङ्गे द्वितीया विभक्तौ एकवचने च अस्ति, अर्थात् हृदयं चित्तम् इति। मम इति पदम् अस्मद् दकारान्त सर्वनाम शब्दे षष्ठी विभक्तौ एकवचने च अस्ति, अर्थात् मदीयः अथवा अस्माकम् इति। विकसितम् इति पदम् वि उपसर्गः कस् धातुः क्त प्रत्ययः विकसित अकारान्त नपुंसकलिङ्गे द्वितीया विभक्तौ एकवचने च अस्ति, अर्थात् प्रफुल्लम् अथवा विशालम् इति। कुरु इति पदम् क्रि उभयपदी धातुः लोट् लकारस्य मध्यमपुरुषस्य एकवचनम् अस्ति, अर्थात् विधेहि अथवा कुर्याः इति भावः। शीर्षकस्य अभिप्रायः अस्ति, हे भगवन्, अस्माकं सर्वेषां चित्तं प्रसन्नं करोतु इति। अत्र पाठस्य आरम्भे एका भूमिका दत्ता अस्ति। वयं तां भूमिकां पठामः। भवन्तः अपि अनुवदन्तु। अस्माकं शरीरं रथवत् अस्ति। 5 अश्वाः एनं वहन्ति। चक्षुः, श्रोत्रं, नासिका, जिह्वा, त्वक् च। मनः एतैः संसारस्य विषयाणाम् उपभोगाय मनुष्यं प्रेरयति। यदि मनुष्यः मनः संयम्य विवेकेन कार्यं करोति तदा जीवने सुखं प्राप्नोति। यदि अविवेकेन कार्यं करोति तदा जीवनं नश्यति। अतः मनसः विकासः अपेक्षितः। वेदेषु अपि कथितं तन्मे मनः शिवसङ्कल्पमस्तु। गीतायाम् अपि उक्तम् असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। अतः कविवरः रवीन्द्र ठाकुर महाभागः एतस्यां कवितायां मनसः विकासार्थम् ईश्वरं प्रति प्रार्थनां करोति। इदानीं शब्दार्थान् भावं च अवगच्छामः। अश्वाः इति पदम् अश्व इति अकारान्त पुंलिङ्गे प्रथमा विभक्तौ बहुवचने च अस्ति, अर्थात् हयाः इति। वहन्ति इति पदम् वः धातुः लट् लकारस्य प्रथमपुरुषस्य बहुवचनान्तरूपं विद्यते, अर्थात् नयन्ति इति भावः। प्रेरयति इति पदम् प्र उपसर्गः ईर् धातुः णिच् प्रत्ययः लट् लकारस्य प्रथमपुरुषस्य एकवचनान्तरूपं विद्यते, अर्थात् प्रेरणां ददाति इति भावः। अपेक्षितः इति पदम् अप् उपसर्गः ईक्ष् धातुः क्त प्रत्ययः अपेक्षित इति अकारान्त पुंलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् वाञ्छितः इति। महाबाहो इति पदम् महाबाहु अकारान्त पुंलिङ्गे संबोधने एकवचने च अस्ति, अर्थात् हे अर्जुन इति भावः। दुर्निग्रहम् इति पदम् दुर्निग्रह इति अकारान्त नपुंसकलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् कठिनम् इति। अभ्यासेन इति पदम् अभ्यास अकारान्त पुंलिङ्गे तृतीया विभक्तौ एकवचने च अस्ति, अर्थात्
पुनः पुनः अभ्यासेन इति भावः। कौन्तेय इति पदं कुन्त्याः अपत्यम्। कुन्ती शब्दात् ढक् प्रत्ययः कौन्तेय अकारान्त पुंलिङ्गे संबोधने एकवचने च अस्ति, अर्थात् हे अर्जुन इति। वैराग्येण इति पदं वैराग्य इति अकारान्त नपुंसकलिङ्गे तृतीया विभक्तौ एकवचने च अस्ति, अर्थात् सांसारिक वासनानाम् अभावेन इति भावार्थः। गृह्यते अर्थात् स्वीक्रियते इति भावः। अधुना पाठस्य आलेखवाचनं कुर्मः। भवन्तः अपि अनुवदन्तु। मानसं मम विकसितं कुरु मानसचर हे। कुरु निर्मलम् उज्ज्वलम् अयि चिरसुन्दर हे। उद्यतम् अतिप्रबुद्धमपि निर्भयं कुरु सुशिवम्। अनलसम् अति निःसंशयं कुरु हे। आन्तरं मम विकसितं कुरु आन्तरतर हे। योजय मां निखिल संगे मुञ्च हे मम बन्धनं। संचारय सकल कर्मसु शान्तं तव छन्दः। चरण पद्मे चित्तं मम निष्पन्दितं कुरु हे। कुरु नन्दितं अतिनन्दितं अभिनन्दितं हे। आन्तरं मम विकसितं कुरु आन्तरतर हे। मानसं मम विकसितं कुरु मानसचर हे। भो मित्राणि, एतत् चित्रं पश्यन्तु। एतत् किम् अस्ति? एतत् चित्रम् अस्ति। एतत् चित्रं कस्य अस्ति? एतत् चित्रं रवीन्द्रनाथ टैगोरस्य अस्ति। एतत् किम् अस्ति? एतत् पुस्तकम् अस्ति। पुस्तकस्य नाम किम् अस्ति? पुस्तकस्य नाम गीताञ्जलिः अस्ति। अस्य पुस्तकस्य लेखकः कः अस्ति? पुस्तकस्य लेखकः रवीन्द्रनाथ टैगोरः अस्ति। भो मित्राणि, साम्प्रतं पाठस्थ पंक्तीनां भावम् अवगच्छामः। प्रथमा पंक्तिः अस्ति मानसं मम विकसितं कुरु मानसचर हे। इदानीम् अन्वयं पश्यामः। हे मानसचर मम मानसं विकसितं कुरु। इदानीं शब्दार्थान् भावं च अवगच्छामः। हे इति अरे इत्यर्थे संबोधन अव्ययवाचक पदम् अस्ति। मानसचर इति मानसचर अकारान्त पुंलिङ्गे संबोधने एकवचने च अस्ति, अर्थात् हे प्रभो इति भावार्थः। मम इति पदम् अस्मद् दकारान्त सर्वनाम शब्दे षष्ठी विभक्तौ एकवचने च अस्ति, अर्थात् मदीयः अथवा कवेः इति भावः। मानसम् अर्थात् हृदयम् चित्तम् इति। विकसितम् इति पदम् वि उपसर्गः कस् धातुः क्त प्रत्ययः अर्थात् प्रफुल्लम् अथवा विशालम् इति। कुरु इति पदम् क्रि उभयपदी धातुः लोट् लकारस्य मध्यमपुरुषस्य एकवचनम् अस्ति, अर्थात् विधेहि इति भावः। अस्याः पंक्तेः भावार्थः अस्ति हे प्रभो मम मनः विशालं भवेत् इति। अधुना प्रश्नोत्तरमाध्यमेन भावम् अवगच्छामः। कुरु अर्थात् कर्तव्यम्। किं कर्तव्यम्? मानसं कर्तव्यम्। मानसम् इत्यनेन कः भावः अस्ति? मानसम् इत्यनेन हृदयम् इति भावः अस्ति। मानसं कीदृशं कर्तव्यम्? मानसं विशालं कर्तव्यम्। वाक्ये मम इति सर्वनामपदं कस्मै अथवा केभ्यः प्रयुक्तम्? वाक्ये मम इति सर्वनामपदं कवये अथवा सर्वेभ्यः प्रयुक्तम्। कस्य अथवा केषां मानसं विशालं कर्तव्यम्?
मम अथवा सर्वेषां मानसं विशालं कर्तव्यम्। कविः कं संबोधयति? कविः मानसचरं संबोधयति। मानसचर इति संबोधनपदेन कः अभिप्रायः? मानसचर इति संबोधनपदेन ईश्वरः इति अभिप्रायः। मम मानसं विकसितं कुरु इत्यस्मिन् वाक्ये कुरु इति क्रियापदस्य कर्तृपदं किम् अस्ति? मम मानसं विकसितं कुरु इत्यस्मिन् वाक्ये कुरु इति क्रियापदस्य कर्तृपदं हे मानसचर त्वम् इति अस्ति। अग्रिमा पंक्तिः अस्ति कुरु निर्मलम् उज्ज्वलम् अयि चिरसुन्दर हे। अन्वयं पश्यामः। हे अयि चिरसुन्दर मम मानसं निर्मलम् उज्ज्वलं कुरु। इदानीं शब्दार्थान् भावं च अवगच्छामः। अयि इति अरे इत्यर्थे संबोधकचिह्नम् अस्ति। चिर इति पदं दीर्घकालात् अथवा दीर्घकालपर्यन्तम् इत्यर्थे प्रयुक्तं विद्यते। सुन्दर इति पदं सुन्दर अकारान्त विशेषणवाचक पुंलिङ्गे संबोधने एकवचने च अस्ति। अर्थात् हे प्रभो इति भावः। निर्मलम् इति निर्मल अकारान्त विशेषणवाचक नपुंसकलिङ्गे द्वितीया विभक्तौ एकवचने च अस्ति। अर्थात् शुद्धम् इति। उज्ज्वलम् इति पदम् उत् उपसर्गः ज्वल धातुः उज्ज्वल इति अकारान्त विशेषणवाचक नपुंसकलिङ्गे द्वितीया विभक्तौ एकवचने च अस्ति। अर्थात् कान्तियुक्तम् प्रकाशितम् इति। कुरु इति पदं क्रि उभयपदी धातुः लोट् लकारस्य मध्यमपुरुषस्य एकवचनम् अस्ति। अर्थात् विधेहि अथवा कुर्याः इति भावः। भावार्थं पश्यन्तु। हे भगवन् मम चित्तं पवित्रं प्रकाशयुक्तं कुरु इति भावः। वस्तुतः कविः स्व उदाहरणद्वारा सर्वेषां जनानां मानसस्य कालुष्यं दूरीकर्तुम् ईश्वरं प्रार्थयति। अधुना प्रश्नोत्तरमाध्यमेन पाठस्य भावम् अवगच्छामः। उज्ज्वलम् अर्थात् प्रकाशयुक्तं। मनः कीदृशं भवेत्? मनः मलरहितं प्रकाशयुक्तं च भवेत्। मानसं निर्मलम् उज्ज्वलं च कः कुर्यात्? मानसं निर्मलम् उज्ज्वलं च ईश्वरः कुर्यात्। निर्मलम् इत्यनेन कः भावः अस्ति? निर्मलम् इत्यनेन शुद्धम् इति भावः अस्ति। निर्मलम् इत्यत्र समासः विग्रहश्च कः अस्ति? निर्मलम् इत्यत्र बहुव्रीहि समासः निर्गतं मलं यस्मात् इति विग्रहश्च अस्ति। कविः कं संबोधयति? कविः ईश्वरं संबोधयति। कविः ईश्वरं कथं संबोधयति? कविः ईश्वरम् अयि चिरसुन्दर हे इत्यनेन संबोधयति। अत्र अयि चिरसुन्दर हे इति प्रयोगः कस्य कृते कृतः? अत्र अयि चिरसुन्दर हे इति प्रयोगः ईश्वरस्य कृते कृतः। अयि चिरसुन्दर इति संबोधनपदेन कः अभिप्रायः अस्ति? अयि चिरसुन्दर इति संबोधनपदेन हे प्रभो अथवा हे सृष्टिकर्ता इति अभिप्रायः अस्ति। कविः किमर्थं प्रार्थयति? कविः मनसः विकासार्थं प्रार्थयति। कविः कस्य केषां वा मनसः विकासार्थं प्रार्थयति? कविः स्वस्य सर्वेषां मनुष्याणां च मनसः विकासार्थं प्रार्थयति। अग्रिमा पंक्तिः अस्ति उद्यतम् अतिप्रबुद्धम् अपि निर्भयं कुरु हे। अन्वयं पश्यामः। हे उद्यतम् अतिप्रबुद्धम् अपि निर्भयं कुरु। इदानीं शब्दार्थान् भावं च अवगच्छामः। उद्यतम् इति पदम् उत् उपसर्गः यं धातुः क्त प्रत्ययः उद्यत इति अकारान्त विशेषणवाचक नपुंसकलिङ्गे द्वितीया विभक्तौ एकवचने च अस्ति। अर्थात् उन्नतम् इति। अतिप्रबुद्धम् इति पदं प्र उपसर्गः बुध धातुः क्त प्रत्ययः प्रबुद्ध इति अकारान्त विशेषणवाचक नपुंसकलिङ्गे द्वितीया विभक्तौ एकवचने च अस्ति। अर्थात् अत्यधिकं जागरितम् इति भावार्थः। अपि
इति निश्चयार्थवाचकः अव्ययवाचकपदम् अस्ति। निर्भयम् इति पदं निर्भय इति अकारान्तविशेषणवाचक नपुंसकलिङ्गशब्दः द्वितीया विभक्तौ एकवचने च अस्ति, अर्थात् भयरहितम् इति। कुरु इति पदं कृ उभयपदी धातुः लोट् लकारस्य मध्यमपुरुषस्य एकवचनम् अस्ति, अर्थात् कुर्याः इति। भावार्थः अस्ति, हे प्रभो अस्माकम् अर्थात् जनानां हृदयम् उन्नतम् अत्यधिकं जागरूकं भयरहितं च कुरु इति भावः। अधुना प्रश्नोत्तरमाध्यमेन भावम् अवगच्छामः। ईश्वरः अस्माकं मनः कीदृशं कुर्यात्? ईश्वरः अस्माकं मनः उद्यतम् अतिप्रबुद्धं निर्भयं च कुर्यात्। उद्यतम् इत्यनेन कः अभिप्रायः अस्ति? उद्यतम् इत्यनेन उन्नतम् इति अभिप्रायः अस्ति। अतिप्रबुद्धम् इति पदेन कः अभिप्रायः अस्ति? अतिप्रबुद्धम् इति पदेन अत्यधिकं जागरितम् इति अभिप्रायः अस्ति। हे ईश्वर, उद्यतम् अतिप्रबुद्धम् अपि निर्भयं कुरु इति कः वदति? हे ईश्वर, उद्यतम् अतिप्रबुद्धम् अपि निर्भयं कुरु इति कविः रवीन्द्रनाथ ठाकुरः वदति। हे ईश्वर, उद्यतम् अतिप्रबुद्धम् अपि निर्भयं कुरु इत्यस्मिन् वाक्ये कविः कं प्रति वदति? हे ईश्वर, उद्यतम् अतिप्रबुद्धं च अपि निर्भयं कुरु इत्यस्मिन् वाक्ये कविः ईश्वरं प्रति वदति। मम अथवा अस्माकम् इत्यनेन कः भावः? मम अथवा अस्माकम् इत्यनेन सर्वेषां जनानाम् इति भावः। अग्रिमा पङ्क्तिः अस्ति, तुशिवम् अनलसम् अति निःसंशयं कुरु हे। अन्वयं पश्यामः। हे सुशिवम् अनलसम् अति निःसंशयं कुरु। इदानीं शब्दार्थान् भावं च अवगच्छामः। सुशिवम् इति पदं सुशिव अकारान्त विशेषणवाचक नपुंसकलिङ्गे द्वितीया विभक्तौ एकवचने च अस्ति, अर्थात् सम्यक् प्रकारेण कल्याणमयम् इति भावः। अनलसम् इति पदं न अलसम् इति अनलसम् न तत्पुरुष समासः अस्ति। अनलस इति अकारान्त विशेषणवाचक नपुंसकलिङ्गे द्वितीया विभक्तौ एकवचने च अस्ति, अर्थात् स्फूर्तियुक्तम् अथवा चैतन्ययुक्तम् इति भावः। अति इति अतिशयार्थवाचक अव्ययपदम् अस्ति। निःसंशयम् इति निःसंशय इति अकारान्त विशेषणवाचक नपुंसकलिङ्गे द्वितीया विभक्तौ एकवचने च अस्ति, अर्थात् सन्देहरहितम् इति। भावः अस्ति, हे प्रभो सर्वेषां जनानां हृदयं मङ्गलभावयुक्तं चैतन्ययुक्तं सन्देहरहितं च कुरु इति भावः। अधुना प्रश्नोत्तरमाध्यमेन भावम् अवगच्छामः। कुरु अर्थात् कुर्यात्। ईश्वरः अस्माकं मनः कीदृशं कुर्यात्? ईश्वरः अस्माकं मनः निःसंशयं कुर्यात्। निःसंशयम् इति पदेन कः अभिप्रायः अस्ति? निःसंशयम् इति पदेन सन्देहरहितम् इति अभिप्रायः अस्ति। निःसंशयम् इत्यत्र कः समासः अस्ति? निःसंशयम् इत्यत्र बहुव्रीहि समासः अस्ति। ईश्वरः अस्माकं मनः कियत् निःसंशयं कुर्यात्? ईश्वरः अस्माकं मनः अति निःसंशयं कुर्यात्। अति इत्यनेन कः आशयः अस्ति? अति इत्यनेन अतिशयः इति आशयः अस्ति। पुनः ईश्वरः मनः कीदृशं कुर्यात्? पुनः ईश्वरः मनः सुशिवं कुर्यात्। सुशिवम् इत्यनेन कः भावः अस्ति? सुशिवम् इत्यनेन मङ्गलयुक्तम् इति भावः अस्ति। पुनः ईश्वरः मनः कीदृशं कुर्यात्? पुनः ईश्वरः मनः अनलसं कुर्यात्। अनलसम् इत्यत्र कः समासः विग्रहश्च अस्ति? अनलसम् इत्यत्र नय तत्पुरुष समासः न अलसम् इति विग्रहश्च अस्ति।
अनलसम् इत्यनेन कः अभिप्रायः अस्ति? अनलसम् इत्यनेन स्फूर्तियुक्तम् अथवा चैतन्ययुक्तम् इति अभिप्रायः अस्ति। एतावता अस्माभिः ऋतिका प्रथमः भागः इति संस्कृतपाठ्यपुस्तकस्य पञ्चमपाठस्य प्रथमः भागः पठितः। अग्रिमे द्वितीयभागे पुनर्मिलामः। धन्यवादः।